हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतमस्ति। वयं श्री अरविन्दस्य दी मदर् इति आङ्ग्लपुस्तकस्य संस्कृतभागं पश्यन्तः स्मः। तत्र किं वदन्ति, तत्र श्री अरविन्दः किमुक्तवान् इति। एतावता देवालयः इति अस्माकं शरीरमेव इति देवालये भगवतः प्रतिष्ठापनमिति तत्र वयं किञ्चित् परिशीलनं कृतवन्तः। अग्रे यदि परिशीलयामः, वस्तुतः शक्तिद्वयमिति। अधस्तः अस्माकं अभीप्सा, उपरितः भगवतः अनुग्रहः, द्वयोः मेलनं यदि भवति तदेव योगः इति। तत्र एतत् सर्वं किमर्थम् इत्युक्ते, ये परिणामम् इच्छन्ति, इदानीम् अस्माकं जीवनस्य एवमेव न एतस्य परिणामम् इच्छन्ति तेषां कृते। ये इच्छन्ति ते एतत् ज्ञात्वा अग्रे गच्छन्ति। परिणामः भवत्येव, तद् अनिवार्यः विषयः एव। ये जानीमः तर्हि तत् ज्ञात्वा परिणामाय प्रयत्नं कुर्वन्तः आनन्दम् अनुभवामः इति। नैतत् कल्प्यतां यत् भगवते निवेदित गुरुहे सत्यम् असत्यं च प्रकाशः अन्धकारः च समर्पणं स्वार्थपरत्वं च सह एव निवासार्थम् अनुमन्तुं शक्यन्ते इति कदापि न चिन्तयन्तु। द्वयमपि भवतः इति न चिन्तयन्तु। सत्यम् असत्यम् इति वदति। अपि च रूपान्तरम् अवश्यमेव सर्वाङ्गीणां स्यात्। इत्युक्ते सर्वदा रूपान्तरणं तु अङ्गीकरणीयमेव। अत एव च यत्किमपि तत् प्रतिरोधकं तस्य सर्वस्य वर्जनमपि सर्वाङ्गीणमेव भवेत्। एषः विषयः। यदा वयं पूर्वम् उक्तवन्तः, चिन्तितवन्तः, तदा यदि रूपान्तरणम् अनिवार्यं तर्हि तस्य विरोधकं यदस्ति तत्सर्वस्यापि वर्जनम् अपि अनिवार्यमेव। त्यज्यताम् इयं मिथ्या धारणा यत् कामं यूयं परमेश्वर निर्धारितान् विनियमान् न पालयथा तथापि भागवत शक्त्या युष्मद्भिः याचनानुसारं युष्मत्कृते सर्वं करिष्यते कर्तव्यमेव च स्यात् इति। एवं न चिन्तयन्तु इति वदति। अत्र किं वदति, यदि वयं किमपि कुर्मः भगवान् अस्मद्वारा एतत् कारयत्येव इति सर्वदा न चिन्तयन्तु। तत् मिथ्याधारणा एव इति स्पष्टं वदति। भगवत् शक्ति यदि इच्छामः, अत्र आगमनम् इच्छामः, तर्हि अस्माकं कामनाः यदस्ति, अस्माकम् अपेक्षाः, अस्माकम् इतरवाञ्छाः ये सन्ति ते सर्वे तथा एव भवन्ति चेदपि कार्यं भवति इति कृपया सर्वदा न चिन्तयन्तु इति। सत्यं सम्पूर्णं च कुरुत स्व आत्मसमर्पणम् तथा एव सर्वम् अन्यत् विधास्यते युष्मभ्यम्। तत्र 100% समर्पणं करणीयं। सर्वाङ्गीणं तत्र समर्पणं भवेत्। मनसा वाचा कर्मणा इति वयं यत् वदामः, तत्सर्वस्यापि समर्पणं भवेत्। तथा एव एतत् परिणामकार्यम् अस्मासु भगवान् प्रविश्य वा करोति। अपि च प्रोटोकाल् इति यदि वयं वदामः, तस्य एवं नियमाः सन्ति।
ये ट्रान्स्फार्मेशन् यदि इच्छामः तर्हि तन्निमित्तं ये तत्र विधयः सन्ति, याः विधयः सन्ति तासां तु अनुसरणम् अनिवार्यम् एव। अपि च त्यज्यताम् इयम् असत्या आलस्यपूर्णा च आशा यत् भागवतशक्तिः युष्माभ्यं समर्पणमपि करिष्यति इति। इत्युक्ते एतत् समर्पणं सरेण्डर् कूडा क्षम्यतां सरेण्डर् अपि तत्र भगवान् एव करोति, अस्मासु कारयति, तदपि तस्य एव कार्यम् इति सर्वदा न चिन्तयन्तु। परमेश्वरः भगवतीं प्रति युष्मत् सर्वं समर्पणम् तत्सर्वमपि अपेक्षते। स्वयं युष्मद्वारा समर्पणं भवतु इति तस्य अपेक्षणं भवति, परं न तत् युष्मासु तत्र बलादारोपयति। इत्युक्ते बलात् तत्र आरोपणं सः न करोति, स्वतन्त्रेण भवान् यदि समर्पणं करोति तदा एव भवति प्रविश्य भगवान् कार्यं करोति इति स्पष्टं वदति। यावन्न समुपैति अपरावर्त्यं रूपान्तरं तावत् यूयं भगवन्तम् अस्वीकर्तुं परित्यक्तुं च यद्वा तं प्रति कृतं स्वकीयम् आत्मदानं परावर्तयितुं प्रतिक्षणं स्वतन्त्राः यदि नाम अस्य आध्यात्मिक परिणाममपि सोढुं समुद्यताः। इत्युक्ते युष्मत् समर्पणम् अवश्यमेव स्वतन्त्रं स्वेच्छाकृतं च भवेत्। तत् सजीवसत्तायाः समर्पणमेव स्यात्, न तु कस्यापि जडस्य स्वयं चलित यांत्रिक आरोपणस्य वा। किमपि रोबो इव तथा किमपि नास्ति। तत्र ये परिणामम् इच्छामः, परिणामम् इत्युक्ते वयं किम् इच्छामः, मानवाः दिव्यमानवाः भवन्तु, भवान् तथा भवितुं शक्नोति इति भगवान् यदि वदति तर्हि तत् यदि साधयितुं वयम् इच्छामः तर्हि कीदृशं समर्पणं भवेत् इति श्री अरविन्दः अत्र वदन् अस्ति। सर्वे अवगतवन्तः इति चिन्तयामि। प्रतिशब्देपि तात्पर्यं तु तत्र एवं यत् न करणीयं तदपि भगवान् सूचितवान् अत्र। इत्युक्ते मिथ्या तत्र अपवादः, तत् सर्वं भगवान् एव करोति इति वा न करणीयम्। अर्धभागं भगवन्तम् इच्छति, अर्धभागं लौकिकं प्रपञ्चम् इच्छति, तदपि न भवतु। इत्युक्ते सर्वं परिणामं यदिच्छति परिणामम् आवश्यकमेव इति सर्वाङ्गीण समर्पणम् अनिवार्यं। तदा एव भगवान् भवन्तं तत्र भवति प्रविश्य स्वकार्यं साधयति। टु बिकम् डिवैन् इन्स्ट्रुमेण्ट्स् वयम् एतत् सर्वं यदि पालयामः तर्हि एव कार्यस्य सिद्धिः भवति। कृपया सर्वदा तत्र अवगन्तुं प्रयत्नं कुर्मः, आचरितुं प्रयत्नं कुर्मः। एतत् सर्वदा स्मर्तव्यम्। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।